दशकं 12 स्वयंभुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहं निपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्ताद् भूयोत कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तदाविदमुदीक्ष्य भवन्तम् उच्चैः विस्मेरतां विधिरगात् सकसूनुभिः स्वैः कोऽसौ अचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् अचितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्चितघोरघोरम् तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रहर्षुलमना परिणध्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवाल् अधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलद परिपूर्णदक्ष्ण स्तोतृन्मुनिन् शिश्रयन्नवतेरितत्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रं भ्राम्यत्यमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अघवेशयस्त्वं दृष्ट्वा ददैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधाम् अदधासलीलम् अभ्युद्धरन्नदधरां दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवादिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात्।